प्रियप्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सुगन्धद्रव्यस्य कृष्णमरीचस्य वित्तमूल्यम् अत्युन्नतं याति। मद्रास् मेट्रो रैल् संघः चरित्रविजयं स्थापितवान्। सौदी अरेबिया राष्ट्रेषु प्रथम 5-नक्षत्र रैल् यानं समागच्छति। वार्ताः सविस्तरम्। श्यामसुवर्णमिति प्रख्यातस्य सुगन्धद्रव्यस्य कृष्णमरीचस्य वित्तमूल्यम् अत्युन्नतम् अगात्। 10 वर्षाभ्यन्तरे बृहत्तमं मूल्यमेव अधुना फलग्राहसमये समागच्छति। कर्षकाः संभरणे न उत्सुकाः, परन्तु विक्रये एव तत्पराः। 650 उपरि मूल्यम् अधुना आपणे अस्ति। मद्रास् मेट्रो रैल् संघः एकस्तम्भे 5 रैल् निर्माय चरित्रविजयं स्थापयति स्म। रैल् अभियान्त्रिक शिल्पविस्मयरूपेण अस्य ख्यातिः प्रचरति। केरळराजधान्याम् अनन्तपुरीनगर्यां नेय्यार् जलसम्भरणभूमौ मृगराजानां सिंहानां स्वैरविहारकेन्द्रं प्रारब्धुं प्रवर्तनानि समारब्धानि। चीनराष्ट्रे निर्मितबुद्धिसङ्घस्य स्थापकः लियांग् वेन्फेङ्ग् डीप्सीक् इति नूतन मातृकां स्थापितवान्। अतः एकवर्षाभ्यन्तरे अस्य वित्तपुरोगतिः प्रवर्धमाना 28 कोटि मूल्ये तिष्ठति च। अस्माकं भारतराष्ट्रमपि स्वतन्त्ररूपेण बृहद्भाषा मातृका निर्मितबुद्धि अभियान्त्रिकत्वं विकसयति इति केन्द्रमन्त्री अश्विनी वैष्णव प्रास्तौत्। मध्यपूर्वदेशेषु सौदी अरेबिया राष्ट्रे प्रथम 5-नक्षत्र रैल् यानं डिसर्ट् ड्रीम् मरुप्रदेशस्य स्वप्नम् इति नाम्ना कर्मपथम् आगच्छति। अस्य उद्घाटनं च 26-अधिक-2000 वर्षे संभाविता। राजकीयसुविधायुक्ता 36 घण्टाः यानेऽस्मिन् सन्ति। धन्यवादः।